योगमाया समावृतः मूढो नाभिजानाति लोको मामयं स्वाहा। एताहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां त्वमेव कश्चन स्वाहा। द्वन्द्वमुहेन भारत सर्वभूतानि सम्मोहं सत्ये यान्ति स्वाहा। येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां एत्वं ब्रह्मोह निर्मुक्ता भजन्ते मां दृढव्रताः। यदा मरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्मतद्विदेव पुरुषम् अध्यान्तं कर्म चाखिलं स्वाहा। आदिभूतादिदैवं मां साधयन्ति ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः स्वाहा। भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विज्ञानयोगो नाम सप्तमोऽध्यायः स्वाहा। श्रीमद्भगवद्गीता इति सप्तमः श्री श्रीमद्भगवद्गीता अष्टमोऽध्यायः अक्षरब्रह्मयोगः स्वाहा। ॐ क्लीं नमो भगवते वासुदेवाय स्वाहा। ॐ क्लीं नमो भगवते वासुदेवाय स्वाहा। ॐ क्लीं नमो भगवते वासुदेवाय स्वाहा। वाच स्वाहा। किं तद्ब्रह्म किमद्वाक्यं किं तद्ब्रह्म किमध्यात्मं किं स्वाहा। श्रीगीता महात्म्यं स्वाहा। सर्ववाच स्वाहा। भगवान् परमेशान भक्तिरव्यभिचारिणि प्रारब्धं बुध्यमानस्य कथं भवते प्रभो स्वाहा। विष्णुर्वाच स्वाहा। प्रारब्धं बुध्यमानोऽपि गीताभ्यासः सदा समुक्तसुखी लोके करुणानोपलिप्यते स्वाहा। सोतोवाच स्वाहा। माहात्म्यमेतत् गीताया मया प्रोक्तं सनातनं गीतां तेजपठे तत्फलं लभेत् स्वाहा। संक्षिप्तं स्वाहा। ॐ ह्रीं नमो भगवते वासुदेवाय स्वाहा। ॐ भगवते वासुदेवाय स्वाहा।